श्री अमृत संजीवन धन्वन्तरि स्तोत्रम्। नमो नमो विश्वविभावनाय। नमो नमो लोकसुखप्रदाय। नमो नमो विश्वसृजेश्वराय। नमो नमो मुक्तिवरप्रदाय। नमो नमस्तेऽखिललोकपाय। नमो नमस्तेऽखिलकामदाय। नमो नमस्तेऽखिलकारणाय। नमो नमस्तेऽखिलरक्षकाय। नमो नमस्ते सकलार्तिहर्त्रे। नमो नमस्ते विरुजः प्रकर्त्रे। नमो नमस्तेऽखिलविश्वधर्त्रे। नमो नमस्तेऽखिललोकभर्त्रे। सृष्टं देवं चराचरं जगदिदं ब्रह्मस्वरूपेण ते। सर्वं तत्परिपाल्यते जगदिदं विष्णुस्वरूपेण ते। विश्वं संह्रियते तदेव निखिलं रुद्रस्वरूपेण ते। संसिच्यामृतशेखरैर्हरमहा हृष्टं चिरं जीवय। यो धन्वन्तरि संज्ञया निगदितः क्षीराब्धितो निःसृतो। हस्ताभ्यां जनजीवनाय कलशं पीयूषपूर्णं दधत्। आयुर्वेदमरीरचज्जनरुजां नाशाय सतं मुदा। संसिच्यामृतशेखरैर्हरमहा हृष्टं चिरं जीवय। स्त्रीरूपं वरभूषणाम्बरधरं त्रैलोक्यसम्मोहनं कृत्वा पापयति स्म यः सुरगणान् पीयूषमत्युत्तमं। चक्रे दैत्यगणान् सुधाविरहितान् सम्मुह्य सतं मुदा। संसिच्यामृतशेखरैर्हरमहा हृष्टं चिरं जीवय। चाक्षुषो दधि सम्प्लाव भुवेदपझषाक्रते। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। पृष्ठमन्दरनिर्घूर्णा निद्राक्षकमठाक्रते। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। धरोद्धारहिरण्याक्ष घातक्रोडाक्रते प्रभो। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। भक्तत्रासविनाशात् चण्डत्वनृहरे विभो। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। याञ्चाच्छलबलित्रास मुक्तनिर्जरवामना। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। क्षत्रियारण्यसञ्छेद कुठारकररेणुका। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। रक्षोराजप्रतापाब्धि शोषणाशुगराघव। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। भूभरासुरसन्दोह कालाग्ने रुक्मिणीपते। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। वेदमार्गरता नरः विभ्रान्त्यै बुद्धरूपधृक्। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। कलिवर्णाश्रमास्पष्ट धर्मद्दर्यैकल्किरूपभाक्। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। असाध्याः कष्टसाध्याये महारोगाभयङ्कराः। छिन्धितानाशु चक्रेण चिरं जीवय जीवय। अल्पमृत्युं चापमृत्युं महोत्पातानुपद्रवान्। भिन्धि भिन्धि गदाघातैः चिरं जीवय जीवय। अहं न जाने किमपि त्वदन्यत् समाश्रये नाथ पदाम्बुजं ते। कुरुष्व तद्यन्मनसीप्सितं ते सुकर्मणा केन समक्षमीयाम्। त्वमेव तातो जननी त्वमेव त्वमेव नाथश्च त्वमेव बन्धो। विद्याहीनागारकुलं त्वमेव त्वमेव सर्वं मम देव देव। न मे पराधं प्रविलोकय प्रभो। पराधसिन्धोश्च दयानिधिस्त्वं तातेन दुष्टोऽपि सुतः सुरक्षते। दयालुता तेव तु सर्वदास्मान्। अहह विस्मरनाथ न मां सदा करुणया निजया परिपूरितः। भूय भवान् यदि मे न हि रक्षकः कथमहो मम जीवनमत्र वै। दह दह कृपया त्वं व्याधिजालं विशालं। हर हर करवालं चाल्पमृत्योः करालं। निजजनपरिपालं त्वां भजे भावयालं कुरु कुरु बहुकालं जीवितं मे सदालं। क्लीं श्रीं क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय नाशय। श्रम आरोग्यं कुरु कुरु ह्रीं दीर्घमायुर्देहि स्वाहा। अस्य धारणतो जापा दल्पमृत्युः प्रशाम्यते। गर्भरक्षाकरं स्त्रीणां बालानां जीवनं परं। सर्वे रोगाः प्रशाम्यन्ते सर्वा बाधा प्रशाम्यते। कुदृष्टिजं भयं नश्येत् तथा प्रेतादिजं भयं। नमो नमो विश्वविभावनाय नमो नमो लोकसुखप्रदाय। नमो नमो विश्वसृजेश्वराय नमो नमो मुक्तिवरप्रदाय। नमो नमस्तेऽखिललोकपाय नमो नमस्तेऽखिलकामदाय। नमो नमस्तेऽखिलकारणाय नमो नमस्तेऽखिलरक्षकाय। नमो नमस्ते सकलार्तिहर्त्रे नमो नमस्ते विरुजः प्रकर्त्रे। नमो नमस्तेऽखिलविश्वधर्त्रे नमो नमस्तेऽखिललोकभर्त्रे। सृष्टं देवं चराचरं जगदिदं ब्रह्मस्वरूपेण ते। सर्वं तत्परिपाल्यते जगदिदं विष्णुस्वरूपेण ते। विश्वं संह्रियते तदेव निखिलं रुद्रस्वरूपेण ते। संसिच्यामृतशेखरैर्हरमहा हृष्टं चिरं जीवय। यो धन्वन्तरि संज्ञया निगदितः क्षीराब्धितो निःसृतो। हस्ताभ्यां जनजीवनाय कलशं पीयूषपूर्णं दधत्। आयुर्वेदमरीरचज्जनरुजां नाशाय सतं मुदा। संसिच्यामृतशेखरैर्हरमहा हृष्टं चिरं जीवय। स्त्रीरूपं वरभूषणाम्बरधरं त्रैलोक्यसम्मोहनं कृत्वा पापयति स्म यः सुरगणान् पीयूषमत्युत्तमं। चक्रे दैत्यगणान् सुधाविरहितान् सम्मुह्य सतं मुदा। संसिच्यामृतशेखरैर्हरमहा हृष्टं चिरं जीवय। चाक्षुषो दधि सम्प्लाव भुवेदपझषाक्रते। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। पृष्ठमन्दरनिर्घूर्णा निद्राक्षकमठाक्रते। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। धरोद्धार हिरण्याक्ष घातक्रोडाकृते प्रभो। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। भक्तत्रासविनाशात् चण्डत्वनृहरे विभो। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। याञ्चाच्छलबलित्रास मुक्तनिर्जरवामना। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। क्षत्रियारण्यसञ्छेद कुठारकररेणुका। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। रक्षोराजप्रतापाब्धि शोषणाशुगराघव। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। भूभरासुरसन्दोह कालाग्ने रुक्मिणीपते। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। वेदमार्गरता नरः विभ्रान्त्यै बुद्धरूपधृक्। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। कलिवर्णाश्रमा स्पष्ट धर्मद्दर्यैकल्किरूपभाक्। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। असाध्याः कष्टसाध्याये महारोगा भयङ्कराः। छिन्धितानाशु चक्रेण चिरं जीवय जीवय। अल्पमृत्युं चापमृत्युं महोत्पातानुपद्रवान्। भिन्धि भिन्धि गदाघातैः चिरं जीवय जीवय। अहं न जाने किमपि त्वदन्यत् समाश्रये नाथ पदाम्बुजं ते। कुरुष्व तद्यन्मनसीप्सितं ते। सुकर्मणा केन समक्षमीयाम्। त्वमेव तातो जननी त्वमेव, त्वमेव नाथश्च त्वमेव बन्धो, विद्याहीनागारकुलं त्वमेव, त्वमेव सर्वं मम देव देव। न मे पराधं प्रविलोकय प्रभो, पराधसिन्धोश्च दयानिधिस्त्वं, तातेन दुष्टोऽपि सुतः सुरक्षते, दयालुता तेव तु सर्वदास्मान्। अहह विस्मरनाथ न मां सदा, करुणया निजया परिपूरितः, भूय भवान् यदि मे न हि रक्षकः, कथमहो मम जीवनमत्र वै। दह दह कृपया त्वं व्याधिजालं विशालं, हर हर करवालं चाल्पमृत्योः करालं, निजजनपरिपालं त्वां भजे भावयालं, कुरु कुरु बहुकालं जीवितं मे सदालं। क्लीं श्रीं क्लीं श्रीं नमो भगवते जनार्दनाय, सकलदुरितानि नाशय नाशय, श्रम आरोग्यं कुरु कुरु, ह्रीं दीर्घमायुर्देहि स्वाहा। अस्य धारणतो जापा दल्पमृत्युः प्रशाम्यते, गर्भरक्षाकरं स्त्रीणां बालानां जीवनं परं, सर्वे रोगाः प्रशाम्यन्ते, सर्वा बाधा प्रशाम्यते, कुदृष्टिजं भयं नश्येत् तथा प्रेतादिजं भयं। नमो नमो विश्वविभावनाय, नमो नमो लोकसुखप्रदाय, नमो नमो विश्वसृजेश्वराय, नमो नमो मुक्तिवरप्रदाय, नमो नमस्तेऽखिललोकपाय, नमो नमस्तेऽखिलकामदाय, नमो नमस्तेऽखिलकारणाय, नमो नमस्तेऽखिलरक्षकाय, नमो नमस्ते सकलार्तिहर्त्रे, नमो नमस्ते विरुजः प्रकर्त्रे, नमो नमस्तेऽखिलविश्वधर्त्रे, नमो नमस्तेऽखिललोकभर्त्रे। सृष्टं देवं चराचरं जगदिदं ब्रह्मस्वरूपेण ते, सर्वं तत्परिपाल्यते जगदिदं विष्णुस्वरूपेण ते, विश्वं संह्रियते तदेव निखिलं रुद्रस्वरूपेण ते, संसिच्यामृतशेखरैर्हरमहा चिरं जीवय। यो धन्वन्तरि संज्ञया निगदितः क्षीराब्धितो निःसृतो, हस्ताभ्यां जनजीवनाय कलशं पीयूषपूर्णं दधत्, आयुर्वेदमरीरचज्जनरुजां नाशाय सतं मुदा, संसिच्यामृतशेखरैर्हरमहा चिरं जीवय। स्त्रीरूपं वरभूषणाम्बरधरं त्रैलोक्यसम्मोहनं, कृत्वा पापयति स्म यः सुरगणान् पीयूषमत्युत्तमं, चक्रे दैत्यगणान् सुधाविरहितान् सम्मोह्य सतं मुदा, संसिच्यामृतशेखरैर्हरमहा चिरं जीवय। चाक्षुषो दधि सम्प्लाव भुवेदपझषाक्रते, सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। पृष्ठमन्दरनिर्घूर्णा निद्राक्षकमठाक्रते, सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। धरोद्धार हिरण्याक्ष घातक्रोडाक्रते प्रभो, सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। भक्तत्रासविनाशात् चण्डत्वनृहरे विभो, सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। याञ्चाच्छलबलित्रास मुक्तनिर्जरवामना, सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। क्षत्रियारण्यसञ्छेद कुठारकररेणुक, सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। रक्षोराजप्रतापाब्धि शोषणाशुगराघव, सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। भूभरासुरसन्दोह कालाग्ने रुक्मिणीपते, सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। वेदमार्गरता नरः विभ्रान्त्यै बुद्धरूपधृक्, सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। कलिवर्णाश्रमा स्पष्ट धर्मद्दर्यैकल्किरूपभाक् सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। असाध्याः कष्टसाध्याये महारोगा भयङ्कराः छिन्धितानाशु चक्रेण चिरं जीवय जीवय। अल्पमृत्युं चापमृत्युं महोत्पातानुपद्रवान् भिन्धि भिन्धि गदाघातैः चिरं जीवय जीवय। अहं न जाने किमपि त्वदन्यत् समाश्रये नाथ पदाम्बुजं ते कुरुष्व तद्यन्मनसीप्सितं ते सुकर्मणा केन समक्षमीयां। त्वमेव तातो जननी त्वमेव त्वमेव नाथश्च त्वमेव बन्धो विद्याहीनागारकुलं त्वमेव त्वमेव सर्वं मम देव देव। न मे पराधं प्रविलोकय प्रभो पराधसिन्धोश्च दयानिधिस्त्वं तातेन दुष्टोऽपि सुतः सुरक्षते दयालुता तेव तु सर्वदास्मान्। अहह विस्मरनाथ न मां सदा करुणया निजया परिपूरितः भूय भवान् यदि मे न हि रक्षकः कथमहो मम जीवनमत्र वै। दह दह कृपया त्वं व्याधिजालं विशालं हर हर करवालं चाल्पमृत्योः करालं निजजनपरिपालं त्वां भजे भावयालं कुरु कुरु बहुकालं जीवितं मे सदालं। क्लीं श्रीं क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय नाशय। श्रम आरोग्यं कुरु कुरु ह्रीं दीर्घमायुर्देहि स्वाहा। अस्य धारणतो जापा दल्पमृत्युः प्रशाम्यते गर्भरक्षाकरं स्त्रीणां बालानां जीवनं परं। सर्वे रोगाः प्रशाम्यन्ते सर्वा बाधा प्रशाम्यते कुदृष्टिजं भयं नश्येत् तथा प्रेतादिजं भयं। नमो नमो विश्वविभावनाय नमो नमो लोकसुखप्रदाय नमो नमो विश्वसृजेश्वराय नमो नमो मुक्तिवरप्रदाय नमो नमस्तेऽखिललोकपाय नमो नमस्तेऽखिलकामदाय नमो नमस्तेऽखिलकारणाय नमो नमस्तेऽखिलरक्षकाय नमो नमस्ते सकलार्तिहर्त्रे नमो नमस्ते विरुजः प्रकर्त्रे नमो नमस्तेऽखिलविश्वधर्त्रे नमो नमस्तेऽखिललोकभर्त्रे। सृष्टं देवं चराचरं जगदिदं ब्रह्मस्वरूपेण ते सर्वं तत्परिपाल्यते जगदिदं विष्णुस्वरूपेण ते विश्वं संह्रियते तदेव निखिलं रुद्रस्वरूपेण ते संसिच्यामृतशेखरैर्हरमहा हृष्टं चिरं जीवय। यो धन्वन्तरि संज्ञया निगदितः क्षीराब्धितो निःसृतो हस्ताभ्यां जनजीवनाय कलशं पीयूषपूर्णं दधत्। आयुर्वेदमरीरचज्जनरुजां नाशाय सतं मुदा संसिच्यामृतशेखरैर्हरमहा हृष्टं चिरं जीवय। स्त्रीरूपं वरभूषणाम्बरधरं त्रैलोक्यसम्मोहनं कृत्वा पापयति स्म यः सुरगणान् पीयूषमत्युत्तमं चक्रे दैत्यगणान् सुधाविरहितान् सम्मोह्य सतं मुदा संसिच्यामृतशेखरैर्हरमहा हृष्टं चिरं जीवय। चाक्षुषो दधि सम्प्लाव भुवेदपझषाक्रते सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। पृष्ठमन्दरनिर्घूर्णा निद्राक्षकमठाक्रते सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। धरोद्धार हिरण्याक्ष घातक्रोडाकृते प्रभो सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। भक्तत्रासविनाशात् चण्डत्वनृहरे विभो सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। याञ्चाच्छलबलित्रास मुक्तनिर्जरवामना सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। क्षत्रियारण्यसञ्छेद कुठारकररेणुक सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। रक्षोराजप्रतापाब्धि शोषणाशुगराघव सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। भूभरासुरसन्दोह कालाग्निरुक्मिणीपते सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। वेदमार्गरता नरः विभ्रान्त्यै बुद्धरूपधृक् सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। कलिवर्णाश्रमा स्पष्ट धर्मद्दर्यैकल्किरूपभाक् सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। असाध्याः कष्टसाध्याये महारोगाभयङ्कराः छिन्धितानाशु चक्रेण चिरं जीवय जीवय। अल्पमृत्युं चापमृत्युं महोत्पातानुपद्रवान् भिन्धि भिन्धि गदाघातैः चिरं जीवय जीवय। अहं न जाने किमपि त्वदन्यत् समाश्रये नाथ पदाम्बुजं ते कुरुष्व तद्यन्मनसीप्सितं ते सुकर्मणा केन समक्षमीयां। त्वमेव तातो जननी त्वमेव त्वमेव नाथश्च त्वमेव बन्धो विद्याहीनागारकुलं त्वमेव त्वमेव सर्वं मम देव देव। न मे पराधं प्रविलोकय प्रभो पराधसिन्धोश्च दयानिधिस्त्वं तातेन दुष्टोऽपि सुतः सुरक्षते दयालुता तेव तु सर्वदास्मान्। अहह विस्मरनाथ न मां सदा करुणया निजया परिपूरितः भूय भवान् यदि मे न हि रक्षकः कथमहो मम जीवनमत्र वै। दह दह कृपया त्वं व्याधिजालं विशालं हर हर करवालं चाल्पमृत्योः करालं निजजनपरिपालं त्वां भजे भावयालं कुरु कुरु बहुकालं जीवितं मे सदालं। क्लीं श्रीं क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय नाशय। श्रम आरोग्यं कुरु कुरु ह्रीं दीर्घमायुर्देहि स्वाहा। अस्य धारणतो जापा दल्पमृत्युः प्रशाम्यते गर्भरक्षाकरं स्त्रीणां बालानां जीवनं परं। सर्वे रोगाः प्रशाम्यन्ते सर्वा बाधा प्रशाम्यते कुदृष्टिजं भयं नश्येत् तथा प्रेतादिजं भयं। नमो नमो विश्वविभावनाय नमो नमो लोकसुखप्रदाय नमो नमो विश्वसृजेश्वराय नमो नमो मुक्तिवरप्रदाय नमो नमस्तेऽखिललोकपाय नमो नमस्तेऽखिलकामदाय नमो नमस्तेऽखिलकारणाय नमो नमस्तेऽखिलरक्षकाय नमो नमस्ते सकलार्तिहर्त्रे नमो नमस्ते विरुजः प्रकर्त्रे नमो नमस्तेऽखिलविश्वधर्त्रे नमो नमस्तेऽखिललोकभर्त्रे। सृष्टं देवं चराचरं जगदिदं ब्रह्मस्वरूपेण ते सर्वं तत्परिपाल्यते जगदिदं विष्णुस्वरूपेण ते विश्वं संह्रियते तदेव निखिलं रुद्रस्वरूपेण ते संसिच्यामृतशेखरैर्हरमहा हृष्टं चिरं जीवय। यो धन्वन्तरि संज्ञया निगदितः क्षीराब्धितो निःसृतो हस्ताभ्यां जनजीवनाय कलशं पीयूषपूर्णं दधत्। आयुर्वेदमरीरचज्जनरुजां नाशाय सतं मुदा संसिच्यामृतशेखरैर्हरमहा हृष्टं चिरं जीवय। स्त्रीरूपं वरभूषणाम्बरधरं त्रैलोक्यसम्मोहनं कृत्वा पापयति स्म यः सुरगणान् पीयूषमत्युत्तमं चक्रे दैत्यगणान् सुधाविरहितान् सम्मोह्य सतं मुदा संसिच्यामृतशेखरैर्हरमहा हृष्टं चिरं जीवय। चाक्षुषो दधि सम्प्लाव भुवेदपझषाक्रतै सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। पृष्ठमन्दरनिर्घूर्ण निद्राक्षकमठाक्रतै सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। धरोद्धार हिरण्याक्ष घातक्रोडाकृते प्रभो सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। भक्तत्रासविनाशात् चण्डत्वनृहरे विभो सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। याञ्चाच्छलबलित्रास मुक्तनिर्जरवामना सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। क्षत्रियारण्यसञ्छेद कुठारकररेणुका सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। रक्षोराजप्रतापाब्धि शोषणाशुगराघव सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। भूभरासुरसन्दोह कालाग्निरुक्मिणीपते सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। वेदमार्गरता नरः विभ्रान्त्यै बुद्धरूपधृक् सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। कलिवर्णाश्रमा स्पष्ट धर्मद्दर्यैकल्किरूपभाक् सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। असाध्याः कष्टसाध्याये महारोगाभयङ्कराः छिन्धितानाशु चक्रेण चिरं जीवय जीवय। अल्पमृत्युं चापमृत्युं महोत्पातानुपद्रवान् भिन्धि भिन्धि गदाघातैः चिरं जीवय जीवय। अहं न जाने किमपि त्वदन्यत् समाश्रये नाथ पदाम्बुजं ते कुरुष्व तद्यन्मनसीप्सितं ते सुकर्मणा केन समक्षमीयां। त्वमेव तातो जननी त्वमेव त्वमेव नाथश्च त्वमेव बन्धो विद्याहीनागारकुलं त्वमेव त्वमेव सर्वं मम देव देव। न मे पराधं प्रविलोकय प्रभो पराधसिन्धोश्च दयानिधिस्त्वं तातेन दुष्टोऽपि सुतः सुरक्षते दयालुता तेव तु सर्वदास्मान्। अहह विस्मरनाथ न मां सदा करुणया निजया परिपूरितः भूय भवान् यदि मे न हि रक्षकः कथमहो मम जीवनमत्र वै। दह दह कृपया त्वं व्याधिजालं विशालं हर हर करवालं चाल्पमृत्युः करालं निजजनपरिपालं त्वां भजे भावयालं कुरु कुरु बहुकालं जीवितं मे सदालं। क्लीं श्रीं क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय नाशय। श्रम आरोग्यं कुरु कुरु ह्रीं दीर्घमायुर्देहि स्वाहा। अस्य धारणतो जापा दल्पमृत्युः प्रशाम्यते गर्भरक्षाकरं स्त्रीणां बालानां जीवनं परं। सर्वे रोगाः प्रशाम्यन्ते सर्वा बाधा प्रशाम्यते कुदृष्टिजं भयं नश्येत् तथा प्रेतादिजं भयं। नमो नमो विश्वविभावनाय नमो नमो लोकसुखप्रदाय नमो नमो विश्वसृजेश्वराय नमो नमो मुक्तिवरप्रदाय नमो नमस्तेऽखिललोकपाय नमो नमस्तेऽखिलकामदाय नमो नमस्तेऽखिलकारणाय नमो नमस्तेऽखिलरक्षकाय नमो नमस्ते सकलार्तिहर्त्रे नमो नमस्ते विरुजः प्रकर्त्रे नमो नमस्तेऽखिलविश्वधर्त्रे नमो नमस्तेऽखिललोकभर्त्रे। सृष्टं देवं चराचरं जगदिदं ब्रह्मस्वरूपेण ते सर्वं तत्परिपाल्यते जगदिदं विष्णुस्वरूपेण ते विश्वं संह्रियते तदेव निखिलं रुद्रस्वरूपेण ते संसिच्यामृतशेखरैर्हरमहा हृष्टं चिरं जीवय। यो धन्वन्तरि संज्ञया निगदितः क्षीराब्धितो निःसृतो। हस्ताभ्यां जनजीवनाय कलशं पीयूषपूर्णं दधत्। आयुर्वेदमरीरचज्जनरुजां नाशाय सतं मुदा संसिच्यामृतशेखरैर्हर महा हृष्टं चिरं जीवय। स्त्रीरूपं वरभूषणाम्बरधरं त्रैलोक्यसम्मोहनं कृत्वा पापयति स्म यः सुरगणान् पीयूषमत्युत्तमं। चक्रे दैत्यगणान् सुधाविरहितान् सम्मोह्य सतं मुदा संसिच्यामृतशेखरैर्हर महा हृष्टं चिरं जीवय। चाक्षुषो दधि सम्प्लाव भुवेदपझषाक्रते सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। पृष्ठमन्दरनिर्घूर्णा निद्राक्षकमठाक्रते सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। धरोद्धार हिरण्याक्ष घातक्रोडाकृते प्रभो सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। भक्तत्रासविनाशात् चण्डत्वनृहरे विभो सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। याञ्चाच्छलबलित्रास मुक्तनिर्जरवामना सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। क्षत्रियारण्यसञ्छेद कुठारकररेणुका सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। रक्षोराजप्रतापाब्धे शोषणाशुगराघव सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। भूभरासुरसन्दोह कालाग्ने रुक्मिणीपते सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। वेदमार्गरता नरः विभ्रान्त्यै बुद्धरूपधृक् सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। कलिवर्णाश्रमा स्पष्ट धर्मद्दर्यैकल्किरूपभाक् सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। असाध्याः कष्टसाध्याये महारोगाभयङ्कराः छिन्धितानाशु चक्रेण चिरं जीवय जीवय। अल्पमृत्युं चापमृत्युं महोत्पातानुपद्रवान् भिन्धि भिन्धि गदाघातैः चिरं जीवय जीवय। अहं न जाने किमपि त्वदन्यत् समाश्रये नाथ पदाम्बुजं ते कुरुष्व तद्यन्मनसीप्सितं ते सुकर्मणा केन समक्षमीयाम्। त्वमेव तातो जननी त्वमेव त्वमेव नाथश्च त्वमेव बन्धो विद्याहीनागारकुलं त्वमेव त्वमेव सर्वं मम देव देव। न मे पराधं प्रविलोकय प्रभो पराधसिन्धोश्च दयानिधिस्त्वं तातेन दुष्टोऽपि सुतः सुरक्षते दयालुता तेव तु सर्वदास्मान्। अहह विस्मरनाथ न मां सदा करुणया निजया परिपूरितः भूय भवान् यदि मे न हि रक्षकः कथमहो मम जीवनमत्र वै। दह दह कृपया त्वं व्याधिजालं विशालं हर हर करवालं चाल्पमृत्योः करालं निजजनपरिपालं त्वां भजे भावयालं कुरु कुरु बहुकालं जीवितं मे सदालं। क्लीं श्रीं क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय नाशय। श्रम आरोग्यं कुरु कुरु ह्रीं दीर्घमायुर्देहि स्वाहा। अस्य धारणतो जापा दल्पमृत्युः प्रशाम्यते गर्भरक्षाकरं स्त्रीणां बालानां जीवनं परं। सर्वे रोगाः प्रशाम्यन्ते सर्वा बाधा प्रशाम्यते कुदृष्टिजं भयं नश्येत् तथा प्रेतादिजं भयं। नमो नमो विश्वविभावनाय नमो नमो लोकसुखप्रदाय नमो नमो विश्वसृजेश्वराय नमो नमो मुक्तिवरप्रदाय नमो नमस्तेऽखिललोकपाय नमो नमस्तेऽखिलकामदाय नमो नमस्तेऽखिलकारणाय। नमो नमस्तेऽखिलरक्षकाय। नमो नमस्ते सकलार्तिहर्त्रे। नमो नमस्ते विरुजः प्रकर्त्रे। नमो नमस्तेऽखिलविश्वधर्त्रे। नमो नमस्तेऽखिललोकभर्त्रे। सृष्टं देवं चराचरं जगदिदं ब्रह्मस्वरूपेण ते। सर्वं तत्परिपाल्यते जगदिदं विष्णुस्वरूपेण ते। विश्वं संह्रियते तदेव निखिलं रुद्रस्वरूपेण ते। संसिच्यामृतशेखरैर्हरमहा हृष्टं चिरं जीवय। यो धन्वन्तरिसंज्ञया निगदितः क्षीराब्धितो निःसृतो। हस्ताभ्यां जनजीवनाय कलशं पीयूषपूर्णं दधत्। आयुर्वेदमरीरचज्जनरुजां नाशाय सतं मुदा। संसिच्यामृतशेखरैर्हरमहा हृष्टं चिरं जीवय। स्त्रीरूपं वरभूषणाम्बरधरं त्रैलोक्यसम्मोहनं कृत्वा पापयति स्म यः सुरगणान् पीयूषमत्युत्तमं। चक्रे दैत्यगणान् सुधाविरहितान् सम्मोह्य सतं मुदा। संसिच्यामृतशेखरैर्हरमहा हृष्टं चिरं जीवय। चाक्षुषो दधि सम्प्लाव भुवेदपझषाक्रते। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। पृष्ठमन्दरनिर्घूर्णा निद्राक्षकमठाक्रते। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। धरोद्धार हिरण्याक्ष घातक्रोडाकृते प्रभो। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। भक्तत्रासविनाशात् चण्डत्वनृहरे विभो। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। याञ्चाच्छलबलित्रास मुक्तनिर्जरवामना। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। क्षत्रियारण्यसञ्छेद कुठारकररेणुका। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। रक्षोराजप्रतापाब्धे शोषणाशुगराघव। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। भूभरासुरसन्दोह कालाग्ने रुक्मिणीपते। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। वेदमार्गरता नरः विभ्रान्त्यै बुद्धरूपधृक्। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। कलिवर्णाश्रमा स्पष्ट धर्मद्दर्यैकल्किरूपभाक्। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। असाध्याः कष्टसाध्याये महारोगाभयङ्कराः। छिन्धितानाशु चक्रेण चिरं जीवय जीवय। अल्पमृत्युं चापमृत्युं महोत्पातानुपद्रवान्। भिन्धि भिन्धि गदाघातैः चिरं जीवय जीवय। अहं न जाने किमपि त्वदन्यत् समाश्रये नाथ पदाम्बुजं ते। कुरुष्व तद्यन्मनसीप्सितं ते सुकर्मणा केन समक्षमीयाम्। त्वमेव तातो जननी त्वमेव त्वमेव नाथश्च त्वमेव बन्धो। विद्याहीनागारकुलं त्वमेव त्वमेव सर्वं मम देव देव। न मे पराधं प्रविलोकय प्रभो। पराधसिन्धोश्च दयानिधिस्त्वं तातेन दुष्टोऽपि सुतः सुरक्षते। दयालुता तेव तु सर्वदास्मान्। अहह विस्मरनाथ न मां सदा करुणया निजया परिपूरितः। भूय भवान् यदि मे न हि रक्षकः कथमहो मम जीवनमत्र वै। दह दह कृपया त्वं व्याधिजालं विशालं हर हर करवालं चाल्पमृत्युः करालं। निजजनपरिपालं त्वां भजे भावयालं कुरु कुरु बहुकालं जीवितं मे सदालं। क्लीं श्रीं क्लीं श्रीं नमो भगवते जनार्दनाय। सकलदुरितानि नाशय नाशय। श्रम आरोग्यं कुरु कुरु। ह्रीं दीर्घमायुर्देहि स्वाहा। अस्य धारणतो जापादल्पमृत्युः प्रशाम्यते। गर्भरक्षाकरं स्त्रीणां बालानां जीवनं परं। सर्वे रोगाः प्रशाम्यन्ते सर्वा बाधा प्रशाम्यते। कुदृष्टिजं भयं नश्येत् तथा प्रेतादिजं भयं। नमो नमो विश्वविभावनाय। नमो नमो लोकसुखप्रदाय। नमो नमो विश्वसृजेश्वराय। नमो नमो मुक्तिवरप्रदाय। नमो नमस्तेऽखिललोकपाय। नमो नमस्तेऽखिलकामदाय। नमो नमस्तेऽखिलकारणाय। नमो नमस्तेऽखिलरक्षकाय। नमो नमस्ते सकलार्तिहर्त्रे। नमो नमस्ते विरुजः प्रकर्त्रे। नमो नमस्तेऽखिलविश्वधर्त्रे। नमो नमस्तेऽखिललोकभर्त्रे। सृष्टं देवं चराचरं जगदिदं ब्रह्मस्वरूपेण ते। सर्वं तत्परिपाल्यते जगदिदं विष्णुस्वरूपेण ते। विश्वं संह्रियते तदेव निखिलं रुद्रस्वरूपेण ते। संसिच्यामृतशेखरैर्हरमहा हृष्टं चिरं जीवय। यो धन्वन्तरिसंज्ञया निगदितः क्षीराब्धितो निःसृतो। हस्ताभ्यां जनजीवनाय कलशं पीयूषपूर्णं दधत्। आयुर्वेदमरीरचज्जनरुजां नाशाय सतं मुदा। संसिच्यामृतशेखरैर्हरमहा हृष्टं चिरं जीवय। स्त्रीरूपं वरभूषणाम्बरधरं त्रैलोक्यसम्मोहनं कृत्वा पापयति स्म यः सुरगणान् पीयूषमत्युत्तमं। चक्रे दैत्यगणान् सुधाविरहितान् सम्मुह्य सतं मुदा। संसिच्यामृतशेखरैर्हरमहा हृष्टं चिरं जीवय। चाक्षुषो दधि सम्प्लाव भुवेदपझषाक्रतै। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। पृष्ठमन्दरनिर्घूर्णा निद्राक्षकमठाक्रतै। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। धरोद्धारहिरण्याक्ष घातक्रोडाकृते प्रभो। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। भक्तत्रासविनाशात् चण्डत्वनृहरे विभो। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। याञ्चाच्छलबलित्रास मुक्तनिर्जरवामना। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। क्षत्रियारण्यसञ्छेद कुठारकररेणुका। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। रक्षोराजप्रतापाब्धि शोषणाशुगराघव। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। भूभरासुरसन्दोह कालाग्ने रुक्मिणीपते। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। वेदमार्गरता नरः विभ्रान्त्यै बुद्धरूपधृक्। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। कलिवर्णाश्रमा स्पष्ट धर्मद्दर्यैकल्किरूपभाक्। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। असाध्याः कष्टसाध्याये महारोगा भयङ्कराः। छिन्धितानाशु चक्रेण चिरं जीवय जीवय। अल्पमृत्युं चापमृत्युं महोत्पातानुपद्रवान्। भिन्धि भिन्धि गदाघातैः चिरं जीवय जीवय। अहं न जाने किमपि त्वदन्यत् समाश्रये नाथ पदाम्बुजं ते। कुरुष्व तद्यन्मनसीप्सितं ते सुकर्मणा केन समक्षमीयाम्। त्वमेव तातो जननी त्वमेव त्वमेव नाथश्च त्वमेव बन्धो। विद्याहीनागारकुलं त्वमेव त्वमेव सर्वं मम देव देव। न मे पराधं प्रविलोकय प्रभो। पराधसिन्धोश्च दयानिधिस्त्वं तातेन दुष्टोऽपि सुतः सुरक्षते। दयालुता तेऽवतु सर्वदास्मान्। अहह विस्मरनाथ न मां सदा करुणया निजया परिपूरितः। भूय भवान् यदि मे न हि रक्षकः कथमहो मम जीवनमत्र वै। दह दह कृपया त्वं व्याधिजालं विशालं हर हर करवालं चाल्पमृत्योः करालं। निजजनपरिपालं त्वां भजे भावयालं कुरु कुरु बहुकालं जीवितं मे सदालं। क्लीं श्रीं क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय नाशय। श्रम आरोग्यं कुरु कुरु ह्रीं दीर्घमायुर्देहि स्वाहा। अस्य धारणतो जापा दल्पमृत्युः प्रशाम्यते। गर्भरक्षाकरं स्त्रीणां बालानां जीवनं परं। सर्वे रोगाः प्रशाम्यन्ते सर्वा बाधा प्रशाम्यते। कुदृष्टिजं भयं नश्येत् तथा प्रेतादिजं भयं। नमो नमो विश्वविभावनाय नमो नमो लोकसुखप्रदाय। नमो नमो विश्वसृजेश्वराय नमो नमो मुक्तिवरप्रदाय। नमो नमस्तेऽखिललोकपाय नमो नमस्तेऽखिलकामदाय। नमो नमस्तेऽखिलकारणाय नमो नमस्तेऽखिलरक्षकाय। नमो नमस्ते सकलार्तिहर्त्रे नमो नमस्ते विरुजः प्रकर्त्रे। नमो नमस्तेऽखिलविश्वधर्त्रे नमो नमस्तेऽखिललोकभर्त्रे। सृष्टं देवं चराचरं जगदिदं ब्रह्मस्वरूपेण ते। सर्वं तत्परिपाल्यते जगदिदं विष्णुस्वरूपेण ते। विश्वं संह्रियते तदेव निखिलं रुद्रस्वरूपेण ते। संसिच्यामृतशेखरैर्हरमहा हृष्टं चिरं जीवय। यो धन्वन्तरि संज्ञया निगदितः क्षीराब्धितो निःसृतो। हस्ताभ्यां जनजीवनाय कलशं पीयूषपूर्णं दधत्। आयुर्वेदमरीरचज्जनरुजां नाशाय सतं मुदा। संसिच्यामृतशेखरैर्हरमहा हृष्टं चिरं जीवय। स्त्रीरूपं वरभूषणाम्बरधरं त्रैलोक्यसम्मोहनं कृत्वा पापयति स्म यः सुरगणान् पीयूषमत्युत्तमं। चक्रे दैत्यगणान् सुधाविरहितान् सम्मोह्य सतं मुदा। संसिच्यामृतशेखरैर्हरमहा हृष्टं चिरं जीवय। चाक्षुषो दधि सम्प्लाव भुवेदपझषाक्रते। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। पृष्ठमन्दरनिर्घूर्णा निद्राक्षकमठाक्रते। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। धरोद्धार हिरण्याक्ष घातक्रोडाकृते प्रभो। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। भक्तत्रासविनाशात् चण्डत्वनृहरे विभो। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। याञ्चाच्छलबलित्रास मुक्तनिर्जरवामना। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। क्षत्रियारण्यसञ्छेद कुठारकररेणुका। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। रक्षोराजप्रतापाब्धे शोषणाशुगराघव। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। भूभरासुरसन्दोह कालाग्ने रुक्मिणीपते। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। वेदमार्गरता नरः विभ्रान्त्यै बुद्धरूपधृक्। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। कलिवर्णाश्रमा स्पष्ट धर्मद्दर्यैकल्किरूपभाक्। सिञ्च सिञ्चामृतकणैः चिरं जीवय जीवय। असाध्याः कष्टसाध्याये महारोगा भयङ्कराः। छिन्धितानाशु चक्रेण चिरं जीवय जीवय। अल्पमृत्युं चापमृत्युं महोत्पातानुपद्रवान् भिन्धि भिन्धि गदाघातैः चिरं जीवय जीवय। अहं न जाने किमपि त्वदन्यत् समाश्रये नाथ पदाम्बुजं ते कुरुष्व तद्यन्मनसीप्सितं ते सुकर्मणा केन समक्षमीयां त्वमेव तातो जननी त्वमेव त्वमेव नाथश्च त्वमेव बन्धो विद्याहीनागारकुलं त्वमेव त्वमेव सर्वं मम देव देव। न मे पराधं प्रविलोकय प्रभो पराधसिन्धोश्च दयानिधिस्त्वं तातेन दुष्टोऽपि सुतः सुरक्षते दयालुता तेव तु सर्वदास्मान्। अहह विस्मरनाथ न मां सदा करुणया निजया परिपूरितः भूय भवान् यदि मे न हि रक्षकः कथमहो मम जीवनमत्र वै। दह दह कृपया त्वं व्याधिजालं विशालं हर हर करवालं चाल्पमृत्युः करालं निजजनपरिपालं त्वां भजे भावयालं कुरु कुरु बहुकालं जीवितं मे सदालं। क्लीं श्रीं क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय नाशय। श्रम आरोग्यं कुरु कुरु ह्रीं दीर्घमायुर्देहि स्वाहा। अस्य धारणतो जापा दल्पमृत्युः प्रशाम्यते गर्भरक्षाकरं स्त्रीणां बालानां जीवनं परं सर्वे रोगाः प्रशाम्यन्ते सर्वा बाधा प्रशाम्यते। कुदृष्टिजं भयं नश्येत् तथा प्रेतादिजं भयं। श्रीसुदर्शनसंहितोक्तम् अमृतसञ्जीवन धन्वन्तरि स्तोत्रं श्रीधन्वन्तरि देवार्पणमस्तु। ॐ श्रीधन्वन्तरये नमः।